ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तस्त्रीलिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे तत्र सर्वादौ वयं नासिकाशब्दविषये विशेषं पठितवन्तः। तत्र पद्दन्नो मासन्नषदन्योषन्दोषन् एकञ्चकन्नोदन्नासञ्चस्प्रभृतिषु इत्यनेन सूत्रेण नासिका इत्यस्य शब्दस्य स्थाने नस् इति आदेशः भवति इति तेन शसादौ तत्र नसः नसा इत्यादीनि रूपाणि साधितानि। ततश्च तत्र तृतीया द्विवचने तु नोभ्याम् इति रूपं भवति इति यत्र यत्र विशेषः आसीत् तत्र तत्र ग्रन्थकारेण यदिङ्गितं कृतं यद्यद् रूपम् उक्तं तत्र तत्र अस्माभिः विमर्शः कृतः। तत्र च अन्यानि सर्वाणि अपि रूपाणि नासिका इत्यस्य नसादेशपक्षीयानि रूपाणि नासिका इति शब्दस्य च केवलानि रूपाणि रमावत् यानि भवन्ति तानि अपि साधितानि। तत्र मूले अपि उक्तं यत् पक्षे सुटि च रमावत् नाम रमा शब्दवत् अत्र रूपाणि भवन्ति इति। ततः तत्र अग्रे निशा शब्दः पठितः। तत्र निशा इत्यस्य शब्दस्य स्थाने निश् इति आदेशः भवति इति तत्र पद्दन्नो मास् इत्यनेन एव सूत्रेण इति एतदर्थं तत्र मूले उक्तं निशाया निश् इति। तत्र शसादौ निशः निशा इत्यादीनि रूपाणि दृष्टानि। तत्र भ्यामादौ परतः विशिष्टं कार्यं कर्तुम् अग्रे तत्र अष्टमाध्यायस्य सूत्रमुक्तं व्रश्च भ्रस्जसृजमृज यजराजभ्राजच्छशान् शः इति। तत्र उक्तञ्च व्रश्चादीनां सप्तानां छशान्तयोश्च षकारः अन्तादेशः स्यात् झलिपदान्ते च इति तस्य अर्थः अस्माभिः दृष्टः। तत्र च उक्तं शस्य चष्ट्वेन डः नाम तत्र अन्ते यः षकारः तस्य चष्ट्वेन डकारादेशः भवति इति उक्तं। ततश्च तत्र निड्भ्यां निड्भिः इत्यादीनि रूपाणि अस्माभिः साधितानि। सप्तमी विभक्तेः बहुवचने तु तत्र विशेषः कश्चन उक्तः। तत्र निट्सु निट्सु इति रूपद्वयं भवति। तृतीयं रूपं तु निषादेशाभावपक्षे तत्र निशासु इति भवति। तत्र उक्तं यत् सुपि नाम सुप् इति प्रत्यये परतः अर्थात् सप्तमी विभक्तेः बहुवचनं यः भवति सुप् बहुवचनं यद् भवति सुप् तस्मिन् परतः दहसि धुट् इति पक्षे धुट् तेन धुडागमः भवति चर्त्वं भवति। चर्त्वस्य असिद्धत्वात् चयोदितीयाः शरिपौष्करसादेरिति वाच्यम् इत्यनेन टकारतकारयोः स्थाने टकारथकारौ न भवतः इति अपि अस्माभिः तत्र विस्तरेण अत्र चर्चा कृता। ततः निट्तसु इत्यत्र तकारस्य ष्टुत्वेन टकारादेशः प्राप्यमाणः आसीत्, परन्तु तत् ष्टुत्वम् अत्र न भवतु इति एतदर्थं तस्य निषेधः अत्र स्मारितः ग्रन्थकारेण। सः च निषेधः
तत्र षड्होः कः सि नैव नैव सः च निषेधः न पदान्ताट्टोरणाम् इति स्मारितः। तत्र उक्तम् इति श्रुत्वं न, एवञ्च अत्र श्रुत्वं न भवति। तस्मात् अत्र निट्सु निट्सु इति रूपद्वयं तत्र अस्माभिः साधितं। तृतीयं रूपं तु निषादेशाभावपक्षे भवति निषायाम् इति, निषासु इति बहुवचने। ततः अग्रे तत्रैव नाम निष इति नाम षकारस्य स्थाने षत्वं यदा कुर्मः तदा तत्र षकारस्य जष्ट्वात् पूर्वमेव ककारादेशः प्राप्तः भवेत् इति ककारादेशप्रापकं सूत्रम् अत्र उक्तं। षड्होः कः सि, तस्य अर्थः दृष्टः। षस्य ढस्य च कः स्यात् सकारे परे इति। तत्र उक्तम् इति तु न भवति, नाम अयं ककारादेशः षकारस्य निषत्सु इत्यवस्थायां षकारस्य अयं ककारादेशः तु न भवति। कुतः तत्र उक्तं जष्टुं प्रति असिद्धत्वात् इति। जष्टुं प्रति अस्य कत्वस्य असिद्धत्वं भवति, अतः असिद्धत्वात् तस्य निवृत्तिः भवति, जष्टुम् एव तत्र प्रवर्तते। तर्हि इदमपि विशिष्टं स्वरूपम् अस्माभिः असिद्धत्वस्य ज्ञातम्। असिद्धं शास्त्रं न प्रवर्तते, यच्छास्त्रस्य दृष्टौ यच्छास्त्रम् असिद्धं वर्तते तन्न प्रवर्तते, यत्तु सिद्धं वर्तते तदेव प्रवर्तते इति एतावान् विषयः मूले अस्माभिः पठितः। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तयः इत्थम् अस्माभिः लक्षिताः। जष्टुं प्रत्यसिद्धत्वादिति झराञ्जषोन्ते इत्यपेक्षया षड्होः कः सि इत्यस्य परत्वादिति भावः शसादिषु निषादेशाभावपक्षे सुटिचरमावत् इत्येवं रीत्या एषा पङ्क्तिः गतपाठस्य अन्ते अस्माभिः लक्षिता, अस्याः च समन्वयनम् अपि कृतम्। अयम् अजन्तस्त्रीलिङ्गप्रकरणस्य सप्तमः पाठः तत्र प्रवृत्तः। अधुना तावत् अस्माकं क्रमे अजन्तस्त्रीलिङ्गप्रकरणस्य तत्र अष्टमः पाठः अग्रे आरब्धः भवति। तस्मिन् अष्टमे पाठे अधुना व्रश्च भ्रश्च इति सूत्रसम्बद्धाः केचन विचाराः अस्माभिः अत्र पठनीयाः वर्तन्ते। तत्र व्याख्याता आरभते व्रश्चादिसूत्रे मतान्तरमाः इति। नाम तस्य सूत्रस्य अर्थं कर्तुं तत्र किञ्चन मतान्तरं वर्तते। तन्मतान्तरं कथं वर्तते इति चेत् तदाह तत् कथयति। किं कथयति? केचित्विति मूले पश्यन्तु, मूले किं कथयति? केचित्तु व्रश्चादिसूत्रे दादेर्धातोः घः इति, दादेर्धातोर्धः इति सूत्रात्, नाम अष्टाध्याय्याः क्रमे व्रश्च भ्रश्च इत्यतः पूर्वं दादेर्धातोः इति सूत्रं भवति। तत्र धातोः इति पदं पठितं। कथयति? इति सूत्रात् धातोः इति अनुवर्तयन्ति। धातोः इति पदम् अत्र अनुवृत्त्या लभ्यते इति। समीचीनं। व्याख्याता अत्र कथयति, नाम एतावतः पङ्क्तेः विषये व्याख्याता कथयति एकाचो वशोभश्झषन्तस्य स्थोः इति एकं सूत्रं वर्तते।
कथयति इत्युत्तरसूत्रे धातोः इत्यस्य अनुवृत्त्या मध्ये अपि तदनुवृत्तेः औचित्यादिति भावः। नाम नाम अस्मात् अग्रे नाम व्रश्च इति सूत्रात् अग्रे तत्र एकाचो वशो वषजन्तस्य स्थोः इति सूत्रं वर्तते। तत्र धातोः इत्यस्य पदस्य अपेक्षा वर्तते। अतः मध्ये यत् सूत्रं वर्तते व्रश्च तत्रापि धातोः इत्यस्य अनुवर्तनं भवतु। ततः तत्र अनुवर्तनम् आदाय एव अग्रेपि तस्य सङ्क्रमणं भवतु। अग्रेपि नाम सोपानशः तत् सूत्रम् अत्र आगतं भवतु। अतः मध्येपि तदनुवृत्तेः औचित्यं भवत्येव। यद्यपि सत्यं मण्डूकप्लुतन्यायेनापि बहूनि पदानि अथवा बहूनि सूत्राणि सूत्रस्थपदानि वा मध्यवर्तिनः मध्यवर्तिसूत्राणि विहाय अथवा मध्यवर्तीनि यानि भवन्ति सूत्राणि तेषां स्पर्शम् अकृत्वैव कूर्दनं कृत्वा अग्रे आयान्ति। परन्तु प्रकृते यदि व्रश्च इत्यत्रापि धातोः इत्यस्य अनुवर्तनं भवति तर्हि तत्र व्रश्च इत्यस्य सूत्रस्यापि अर्थः पूर्तिं गच्छति तेषां मते। नाम अन्येषां मते मतान्तरमिदं वर्तते। समीचीनं। तर्हि उक्तम् अनुवृत्त्या मध्येपि तदनुवृत्तेः औचित्यादिति भावः। अग्रे कथयति अनुवृत्तञ्च धातोः इत्येतत् वशयोरेव विशेषणम्। इत्येतत् छशयोः वशयोः इति न छशयोः एव विशेषणं। नाम अन्ते तत्र छशाम् इति उक्तं खलु। सप्तधातवः पठितः ततः परं छशां नाम छकारान्ताः अपि च शकारान्ताः ये वर्तन्ते के ते इति तु सूत्रे नोक्तं। तर्हि तत्र उच्यते एते धातवः ग्राह्याः। एवं खलु। नाम सूत्रे अत्र धातोः इति यदनुवर्तते तद् छ इति वर्णस्य श इति वर्णस्य च विशेषणं भवति। छ नाम धातुः, श इत्यपि धातुः। कीदृशः धातुः? छकारान्तः धातुः। कीदृशः धातुः? शकारान्तः च धातुः। अत्र एवं रीत्या अर्थः अवगन्तव्यः। एवं खलु। कथयति व्रश्चादिषु धातुत्व अव्यभिचारात्। नाम अन्ये ये तत्र पठिताः वर्तन्ते सप्त व्रश्च इत्यादयः सप्त, तेषु तु धातुत्वस्य व्यभिचारः यः कोऽपि नास्ति। नाम ते धातवः एव भवन्ति। तेषां धातुत्वस्य अपायः न सुतरां भवितुमर्हति। ते धातवः एव सन्ति। अतः तेषां धातुत्वं वक्तुं तत्र धातोः इत्यस्य अनुवर्तनं नास्ति। परन्तु अन्ते द्वौ वर्णौ सूत्रे पठितौ वर्तेते, छकारः शकारश्च। तौ कीदृशौ ग्राह्यौ? प्रातिपदिकानाम् अर्थात् सामान्यशब्दस्वरूपाणाम् अन्ते विद्यमानौ शकारछकारौ ग्राह्यौ, छकारशकारौ ग्राह्यौ, अथवा केवलानां धातूनामेव अन्ते विद्यमानौ छकारशकारौ अत्र ग्राह्यौ। चेत् तत्र ते वदन्ति नैव अत्र दादेर्धातुर्गः इत्यस्मात् सूत्रात् धातोः इत्यस्य अनुवर्तनमादाय छकारान्ताः शकारान्ताः एव अत्र के धातवः एव ग्राह्याः इति, न तु प्रातिपदिकानि अथवा अन्यविधानि शब्दस्वरूपाणि इति केचन कथयन्ति। ततः मूले कथयति व्याख्याता तत्र इङ्गितं करोति जष्ट्वेन इति मूले पश्यन्तु। तन्मते जष्ट्वेन जकारे निज्भ्यां
निज्भिः इत्यादीनि रूपाणि भवन्ति इति भावः। कथयति निष्भ्याम् इत्यादौ निष् इत्यस्य धातुत्वाभावात्, नाम निष् इति आदेशः धातुत्वं तु न भजते। षत्वाभावे, नाम षत्वाभावः नाम व्रश्च भ्रश्च इत्यनेन तर्हि तत्र षत्वमपि कर्तुं न शक्यते। झलां जशोन्ते इति जष्ट्वेन, नाम झलां जशोन्ते इत्यनेन जष्ट्वेन शकारस्य स्थानसाम्यात् जकारः इत्यर्थः। इचु येषाणां तालु इति स्थानसाम्यात् शकारस्य स्थाने जकारादेशः भवति। सम्यक्। अतः ते एवमेव भिसि सत्यपि। अतः तेषां मते निज्भ्यां निज्भिः इत्येवं रीत्या रूपाणि भवन्ति। समीचीनं। तत्र कथयति व्याख्याता निज्भ्याम् इत्यत्र कुत्वम् आशङ्क्याः, कुत्वस्य शङ्कां कृत्वा कथयति। कुत्वं तुनेति जष्ट्वस्य असिद्धत्वात् इति मूले पश्यन्तु। चोः कुः इति कुत्वं तु न भवति, नाम जकारस्य स्थाने कुत्वं तु न भवति। पदान्ते झलि इति निमित्तानि तस्य भवन्ति। पदान्ते झलि च वर्गस्य कुत्वं भवति इति तेन उच्यते। एवं खलु चोः कुः इति कुत्वं तु न जष्ट्वस्य असिद्धत्वात् इति। नाम चोः कुः इति तृतीयाध्यायस्य द्वितीयपादस्य 30 सूत्रं भवति। झलाञ्जषोन्ते तु तस्मिन्नेव पादे 29 सूत्रं भवति। तर्हि पूर्वं शास्त्रं चोः कुः इति वर्तते, परं शास्त्रं झलाञ्जषोन्ते इति वर्तते। अतः पूर्वं प्रति परशास्त्रस्य असिद्धत्वं भवति। चोः कुः इति सूत्रं प्रति झलाञ्जषोन्ते इत्यनेन कृतं शकारस्य स्थाने जष्ट्वं जकाररूपं जष्ट्वं यद् वर्तते तद् असिद्धं वर्तते। चोः कुः तत्र शकारमेव पश्यति। अतः प्रकृते तत्र जकारस्य कुत्वेन गकारादेशः भवति, तेन निग्भ्यां निग्भिः इत्यादीनि रूपाणि भवन्ति इत्येवं तु अत्र न शङ्कनीयम्। समीचीनम्। ततः तत्र तद् व्याख्यात्रा उक्तं कुत्वं प्रति इति शेषः, नाम कुत्वं प्रति जष्ट्वम् असिद्धं भवति इति। तच्च कथम् असिद्धं भवति, नियमं वयं जानीमः। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं भवति। अतः समीचीनम्। अग्रे कथयति व्याख्याता इङ्गितं करोति। निच्सु इति मूले पश्यामः। जष्ट्वं श्चुत्वं चर्त्वं निच्सु निच्छु, अर्थात् शकारादेशः येषां मतेन भवति तत्र का स्थितिः भवति, शकारस्य जष्ट्वेन जकारः लभ्यते। निज् सु, नाम सप्तमी बहुवचनस्य इदं रूपं वर्तते। निज् सु, झलां जषोन्ते तेन जष्ट्वं भवति। ततः श्चुत्वं भवति। स्तोश्चुनाश्चुः, एवं खलु। च छ ज, तत्र जष्ट्वानन्तरं जकारः खलु लब्धः। तद् व्याख्यातारं पश्यामः। कथयति निश् सु इति स्थिते शस्य जष्ट्वेन जः, तस्य श्चुत्वेन शः, एवं खलु। स्तोः श्चुनाश्चुः, तत्र स्तुः यः वर्तते तस्य श्चुनायोगे श्चुः भवति इति खलु उच्यते। स्तोः श्चुनाश्चुः। तर्हि पश्यन्तु अत्र किं कथयति। निशसु इति स्थिते शस्य, नाम शकारः यः वर्तते तस्य जष्ट्वेन जः भवति, एवं खलु। ततः मूलेपि उक्तं श्चुत्वं। तर्हि का स्थितिः जाता। निज्
सु ततः कथयति सस्यश्चुत्वेन शः। आम्, निज् सु इत्यत्र इदानीं यः सु इत्यस्य सकारः वर्तते खलु तस्य स्थाने शकारः इत्यर्थः। समीचीनं। का स्थितिः जाता? निज् शु इति स्थितिः जाता। निज् शु इत्यवस्थायाम् अग्रे कथयति जस्य चर्त्वेन चः, यः जकारः वर्तते तस्य खरिवरझलाञ्चरः स्युः इति चर्त्वेन चकारः आगच्छति। निच् शु। सम्यक्। अग्रे कथयति शस्य छत्वविकल्पः। षष्ठोटि पक्षे छत्वं भवति, पक्षे न भवति। यस्मिन् पक्षे छत्वं न भवति तस्मिन् पक्षे निच्छु, यस्मिन् पक्षे छत्वं भवति तस्मिन् पक्षे निच्छु इति रूपं भवति। इति मतान्तरं पुरस्कृत्य सप्तमी बहुवचने निच्छु निच्छु इति रूपद्वयम् अन्येषां मते यद्भवति तदपि अत्र अस्माकं कृते ग्रन्थकारेण बोधितम्। समीचीनम्। इति निशाशब्दविषये अयं विशेषः अत्र भवति। अधुना अग्रे अत्र वार्तिकं किञ्चन वर्तते। तत्र व्याख्याता इङ्गितं करोति मांसपृतना मांसपृतना इति। मूले पश्यन्तु। मांसपृतना सानूनां मांसपृत्स्वनो वाच्याः शसादौ वा इति। मांसञ्च पृतना च सानुश्च मांसपृतना सानवः तेषां मांसपृतना सानूनाम् इतरेतरयोगद्वन्द्वः अत्र भवति। मांसपृत्स्वनः तत्र मांश्च पृथ् च स्नुश्च मांसपृत्स्नवः प्रथमा विभक्तेः बहुवचनान्तम् इदं रूपं भवति। इतरेतरयोगद्वन्द्वः अत्र भवति। इत्येते आदेशाः वाच्याः। तत्र इदानीम् एतं पश्यामः। व्याख्यातारं किं कथयति पश्यन्तु। आम्, वार्तिके अन्यानि अपि पदानि सन्ति खलु। वाच्याः इति प्रथमान्तं शसादौ शस आदिः वर्तते यस्य सः शसादिः तस्मिन् शसादौ वा विकल्पेन वा इति अव्ययं भवति। इदानीं पश्यामः व्याख्यातारं सः अर्थं कथयन् अस्ति वार्तिकस्य। किं कथयति पश्यन्तु। मांसपृतना सानु इत्येतेषां मांसपृत् स्नु इत्यादेशाः वाच्याः इत्यर्थः। नाम इति एते आदेशाः भवन्ति। समीचीनं। कथयति पद्दन्नो इति सूत्रे वार्तिकमेतत् पद्दन्नो मासन्निषदन् इत्यादि सूत्रे इदं वचनं वार्तिकत्वेन पठ्यते। वार्तिकत्वेन एव च अत्रापि मूले निर्देशः कृतः अस्ति अस्य वचनस्य। कथयति अत एव आह शसादौ वेति इति। नाम तत्रापि पद्दन्नो मास इत्यनेनापि शसादौ शस्प्रभृतिषु विकल्पेन खलु उच्यन्ते आदेशाः। अतः सूत्रे मुख्यः विषयः यः वर्तते नाम एतेषां शसादिषु पदादयः ये आदेशाः वर्तन्ते ते सूत्रे यथा विकल्पेन विधीयमानाः सन्ति तथा वार्तिकेन अपि विकल्पेन एव विधीयन्ते। एवं खलु। अतः शसादौ विकल्पेन एते त्रयः आदेशाः भविष्यन्ति। एते च त्रयः आदेशाः सूत्रे न पठिताः परन्तु प्रयोगं लक्ष्यीकृत्य वार्तिककर्ता उक्ताः। व्याख्याता कथयति पद्दन् इति सूत्रस्य शसादौ विकल्पेन प्रवृत्तेरिति भावः
एषा पङ्क्तिः व्याख्याता उक्ता। तत्रापि विकल्पः वर्तते, अतः तत्सम्बद्धेन वार्तिकेनापि विकल्पेन तत्र कार्यं क्रियमाणं वर्तते इति भावः। अग्रे कथयति मांससानुशब्दयोः अस्त्रीलिङ्गत्वात्। मांसशब्दः स्त्रीलिङ्गेन भवति, सानुशब्दोऽपि स्त्रीलिङ्गेन भवति। कथयति पृतनाशब्दस्य एव शसादौ पृदादेशमुदाहरति। वयं तु परन्तु किं प्रकरणं पठन्तः स्मः? वयं तु अजन्तस्त्रीलिङ्गप्रकरणं पठन्तः स्मः। तत्रापि किमन्ताः शब्दाः अस्माभिः पठ्यमानाः वर्तन्ते इति चेत् आकारान्ताः शब्दाः अस्माभिः पठ्यमानाः वर्तन्ते। तर्हि तत्र आकारान्तेषु शब्देषु कश्चन पृतना इति शब्दः वर्तते, तस्य शब्दस्य विशेषः अस्ति अत्र उच्यमानः। समीचीनम्। अतः तस्य स्थाने पृदादेशः भवति इति एतेन वार्तिकेन सह सम्बन्धः अत्र वर्तते। आम्, मांसशब्दः अपि च तत्र सानु इति च शब्दः, तयोः विशेषः तौ शब्दौ तयोः लिङ्गानुसारं यस्मिन् यल्लिङ्गसम्बद्धे प्रकरणे उपस्थितौ भविष्यतः तत्रैव तयोः विशेषः वक्ष्यते। सद्यः आकारान्तस्त्रीलिङ्गशब्दः वर्तते, अतः वार्तिके आकारान्तस्त्रीलिङ्गशब्दस्य एव आदेशविषये तत्र चर्चा करिष्यते, क्रियमाणा च अस्ति। कथयति पृत इति तत्र पृतना पृतने पृतनाः एवं रीत्या प्रथमाविभक्तौ रूपाणि भवन्ति। ततश्च द्वितीयायां पृतनां पृतने इति भवति। शसादिषु तु रूपद्वयं द्वयं। तत्र पृतः पृतनाः इति रूपं भवति, तदेव पृतः इति शसि परतः रूपं दत्तं वर्तते। पृतः पृत् अस्पृतः, तत्र जष्ट्वेन तकारस्य स्थाने दकारस्तु न भवति, यतोहि पदत्वं न भवति, पदस्य यजिवम् इति भसंज्ञया बाधः तत्र भवति। अतः तत्सर्वम् अस्माभिः पद्दन्नोमास इत्यत्र पतः इत्यादीनां रूपाणां साधनवेलायां पठितं। दतः दता इत्यादि नाम दन्तशब्दस्य दत् इति आदेशः यत्र कृतः तेषां रूपाणां साधनवेलायां विस्तरेण पठितम्। अग्रे कथयति तत्र पृता इति रूपं दत्तं तृतीयाविभक्तेः एकवचनस्य मूले, पक्षे अपि च द्विवचनस्य रूपं पृद्भ्याम् इति दत्तं। ततश्च अग्रे तत्र उक्तं पक्षे सुटिचरमावत् इति। पक्षे अपि च सुटिपरतः रमाशब्दवत् तत्र रूपाणि भवन्ति इति। तर्हि अस्य सर्वाणि रूपाणि कथम् इति चेत् प्रथमा उक्ता एव, द्वितीया अपि उक्ता। तत्र बहुवचने पृतः पृतनाः इति रूपद्वयं भवति। ततः पूर्वं सम्बोधनमपि वक्तव्यं, हे पृतने हे पृतने हे पृतनाः इत्येवं रीत्या सम्बोधने रूपाणि ज्ञेयानि। तृतीयायां तु पृता पृतनया पृद्भ्यां पृतनाभ्यां पृद्भिः पृतनाभिः। चतुर्थ्यां पृते पृतनायै पृद्भ्यां पृतनाभ्यां पृद्भ्यां पृतनाभ्यः इत्येवं रूपाणि। पञ्चम्यां पृतः पृतनायाः पृद्भ्यां पृतनाभ्यां पृद्भ्यः पृतनाभ्यः। षष्ठ्यां पृतः पृतनायाः पृतोः पृतनयोः पृतां पृतनानां। सप्तम्यां तावत् पृतिपृतनायां ततश्च पृतोः पृतनयोः पृत्सु पृतनासु इत्येवं रीत्या अत्र अन्यानि सर्वाणि रूपाणि अस्माभिः ज्ञातव्यानि। यत्र विकल्पः अस्ति तत्र विकल्पं मनसि कृत्य।
अग्रे व्याख्याता कथयति गोपा विश्वपावदिति मूले पश्यन्तु तत्र गोपा विश्वपावत् इत्युक्तं तत्र व्याख्याता कथयति आबन्तत्वाभावात् न सुलोपः इत्यर्थः। नाम गोप इत्यस्य शब्दस्य यः आकारः अन्ते श्रूयते सः आकारः आपस्सकाशात् लब्धः इति नास्ति। गां पाति इति गोप इति शब्दः अस्माभिः तत्र पूर्वम् आकारान्तपुल्लिङ्गप्रकरणे पठितः। तद्वदेव स्त्रीलिङ्गे अपि रूपं भवति, तत्र परिवर्तनमेव नास्ति। गोपाः गोपौ गोपाः हे गोपाः हे गोपौ हे गोपाः गोपां गोपौ गोपः गोपा गोपाभ्यां गोपाभिः गोपे गोपाभ्यां गोपाभ्यः गोपः गोपाभ्यां गोपाभ्यः गोपः गोपोः गोपां गोपी गोपोः गोपासु इत्येवं रीत्या पुल्लिङ्गवदेव रूपाणि अस्य शब्दस्यापि सर्वाणि ज्ञातव्यानि। सर्वाः रूपसिद्धयः पूर्वम् अस्माभिः सविस्तरम् अजन्तपुल्लिङ्गप्रकरणे कृताः, तथैव अत्रापि अवगन्तव्यम्। कथयति अग्रे इत्यादन्ताः, मूलेपि इदमेव उक्तम् इत्यादन्ताः। नाम स्त्रीलिङ्गप्रकरणे आकारान्ताः शब्दाः इमे अत्र सम्पन्नाः भवन्ति इति भावः। ह्रस्व अकारान्तास्तु शब्दाः न भवन्ति इति अस्माभिः पूर्वमेव चर्चितम्। दीर्घ आकारान्तास्तु भवन्ति, अतः प्रत्याहारसूत्रवर्णक्रमानुसारं सर्वादौ पुरतः अकारस्य दीर्घभेदः आ इत्येव उपस्थितः भवति, नाम अकारानन्तरम्। अतः तत्सम्बन्धीनि रूपाणि एव अत्र आदौ उक्तानि। ततश्च तत्र अग्रे क्रमः भवति इ वर्णस्य। अतः व्याख्याता तत्र कथयति अथ इदन्तानि निरूप्यन्ते। इकारान्ताः शब्दाः अधुना अत्र निरूप्यन्ते, तेषां निरूपणं क्रियते। तत्र कथयति मूले मतिशब्दः प्रायेण हरिवदिति व्याख्याता तत्र इङ्गितं कुर्वन्नस्ति। मतिशब्दः प्रायेण हरिवत्। हरिशब्दस्य रूपाणि अस्माभिः सर्वाणि अपि साधितानि, तानि अस्माकं बुद्धौ स्युः एव। तत्र पठिता या प्रक्रिया, तस्याः प्रक्रियायाः अपि स्मरणम् अस्माकं स्यादेव। अतः हरिशब्दस्य यथा रूपाणि साधितानि, हरिः हरिहरयः, तद्वत् मतिः मतीमतयः इत्यादीनि रूपाणि अपि प्रायशः भवन्ति इत्युक्तम्। प्रायेण इत्युक्तं। तर्हि प्रायशब्दस्य को अर्थः तत्र कथयति व्याख्याता प्रायशब्दः बहुलपर्यायः, नाम आधिक्येन। कुतः तत्र प्रमाणं किं? तत्र कोशप्रमाणं यच्छति। प्रायो भूम्नि इत्यमरः, तस्मिन् तत्र अमरकोशे उक्तमस्ति प्रायशब्दः भूम्नः अर्थे उपयुज्यते। भूमा एकवचनस्य प्रथमविभक्तेः एकवचनस्य रूपं भवति भूमन् इति शब्दस्य, तस्य सप्तमीविभक्तेः एकवचने भूम्नि इति रूपं भवति। भूमा भूमानो भूमानः इति तस्य सप्तम्यन्तं, तस्य च अर्थः भवति आधिक्यम् इति, अथवा प्रायः इति अर्थः। आधिक्यार्थे भूमन् शब्दः प्रयुज्यते। भूमनिन्दा प्रशंसासु इति इत्यादि कारिकाः काचित् प्रसिद्धः वर्तते तद्धितेषु मत्वर्थप्रकरणे। तत्रापि अयं शब्दः अस्माभिः पठिष्यते। भूमन् इति शब्दः नकारान्तः भवति। समीचीनम्।
कथयति इह तु ईषद् ऊनत्वे वर्तते। नाम अत्र बहुलपर्यायः नाम प्रायार्थे नास्ति, अत्र तु ईषदूनत्वे वर्तते, नाम प्रायशब्दः ईषदूनत्वे वर्तते इति। अग्रे कथयति प्रकृत्यादित्वा तृतीया, प्रकृत्यादिभ्य उपसङ्ख्यानम् इति अस्माभिः किञ्चन वार्तिकं तत्र कारकप्रकरणे पठिष्यते। प्रकृत्या चारु इत्यादीनि रूपाणि खलु उच्यन्ते, तर्हि प्रकृते अपि प्रायशब्दः यः वर्तते तस्य प्रकृत्यादिगणे अन्तर्भावः मन्यते, तत्र अन्तर्भावं मत्वा अत्र तृतीयायाः निर्वाहः क्रियते प्रायेण। किञ्च इदं व्याख्याता कथयति क्वचित् इत्थमपि श्रूयते यत् प्रायेण इति तृतीया विभक्तिप्रतिरूपकम् अव्ययम् अपि भवति। प्रायः इति अव्ययत्वेनापि व्यवह्रियते इति अपि श्रूयते, परन्तु उभयथापि भवितुम् अर्हति। यतः केचन शब्दाः अव्ययत्वेनापि दृश्यन्ते, अनव्ययत्वेनापि दृश्यन्ते। यथा अस्ति इति क्रियापदम् अस्ति, तत् क्रियाविभक्तिप्रतिरूपकम् अव्ययम् अपि भवति। अपि च अस् भुवि इति धातोः लटे लटि प्रथमपुरुषस्य एकवचने क्रियापदमपि भवति। तत्सर्वं सः सर्वोऽपि विशेषः अस्माभिः षड्लिङ्ग् प्रकरणस्य पठनानन्तरम् अव्ययप्रकरणे विस्तरेण ज्ञास्यते। समीचीनम्, अस्तु। तर्हि अत्र तु परन्तु ईषद ऊनत्वार्थे तत्र प्रायशब्दः वर्तते, नाम हरिशब्दवत् वर्तते प्रायेण, परन्तु समग्रतया न, क्वचित् भेदः वर्तते इति भावः। कथयति अग्रे मतिशब्दः ईषद् ऊन हरिशब्दवत् प्रत्येतव्यः इत्यर्थः। हरिशब्दवत् यथा वर्तते तथा ईषत् प्रत्येतव्यः, ज्ञातव्यः, तद्वद् अस्य रूपाणि भवन्ति इति अत्र भवति इति अत्र मन्तव्यम् इति। तर्हि प्रथमा विभक्तिः मतिः, मती, मतयः वयं जानीमः, वयं स्मरामः। तत्र यत् तत्र हरिशब्दवेलायां, हरिशब्दपठनवेलायाम् अकारान्तपुल्लिङ्गेषु तत्र हरिशब्दः यदा अस्माभिः पठितः तदा तत्र एकवचने तु क्लेशः नास्ति, सुप्रत्ययः आगच्छति, सस्य ऋत्वे विसर्गे सति हरिः इति भवति, तद्वदत्रापि मतिः इति सिद्ध्यति। तर्हि तत्र द्विवचने पूर्वसवर्णदीर्घः इति पठितः, अत्रापि तद्वत् औ इति प्रत्यये परतः पूर्वसवर्णदीर्घः भवति। मति औ इत्यत्र पूर्वपरयोः स्थाने इ यः पूर्वं वर्तते तस्य दीर्घः वर्णः आगच्छति, मती इति भवति। बहुवचने तु मति जस् इत्यवस्थायां तत्र जसि च इत्यनेन सूत्रेण ह्रस्वस्य अङ्गस्य गुणः स्यात् जसि परे इत्युच्यते। अतः मते अस्, ततः अयादेशः मतय अस्, मतयस्, सस्य ऋत्वे विसर्गे सति मतयः इति च रूपं तत्र सिद्धं भवति। समीचीनं। ततः तत्र कथयति व्याख्याता, पश्यन्तु। व्याख्याता ग्रन्थकारेण च तु तत्र द्वितीयाविभक्तेः बहुवचने विशेषः उच्यमानः वर्तते, परन्तु अत्र द्वितीयाविभक्तेः एकवचनमपि अस्माभिः साधनीयं। तत्र हरिम् इति सत्यं द्वितीयातः पूर्वमपि सम्बोधनप्रथमा अपि द्रष्टव्या। तत्र सम्बोधनप्रथमायां प्रकृते तदेव हरिशब्दात् हे हरि इत्यस्मात् सुप्रत्ययः भवति। तत्र ह्रस्वस्य गुणः इत्यनेन मति इत्यत्र इकारस्य गुणः क्रियते। ततः च हरे क्षन्तव्यः हे मते सु इत्यवस्थायां तस्य सु इति प्रत्ययस्य
तत्र एङ् ह्रस्वात् सम्बुद्धेः इत्यनेन लोपः भवति। हे मते द्विवचने हे मती, बहुवचने च हे मतयः इत्येवं रीत्या अत्र रूपाणि सम्बोधने अस्माभिः हरिशब्दवदेव अवगन्तव्यानि। तेषां रूपाणां नाम मतिशब्दस्य रूपाणां साधनव्याजेन हरिशब्दनिरूपणावसरे या प्रक्रिया अस्माभिः पठिता तस्याः प्रक्रियायाः अपि स्मरणं भवति। द्विवचने पूर्ववदेव हरि इति रूपं भवति पूर्वसवर्णदीर्घे सति। ततश्च तत्र कथयति शशिविशेषमाह, यतः शशिभेदः अस्ति। तत्र तु अस्माभिः हरीन् इति रूपं पठितं, पूर्वसवर्णदीर्घः भवति, तदनन्तरं तत्र तस्मात् छसो नः पुंसि इत्यनेन सकारस्य नत्वं भवति। हरीस् इत्यवस्थायां सकारस्य नत्वे सति हरीन् इति रूपं वयं साधितवन्तः। परन्तु अत्र तु तथा न भवति, अत्र तु अस्ति तत्र कश्चन भेदः। अतः तत्र कथयति शशिविशेषमाह स्त्रीत्वात् नत्वाभावः इति मूले पश्यन्तु। स्त्रीत्वां नत्वाभावः नाम पूर्वसवर्णदीर्घः भवति, मतीस् इति स्थितिः लभ्यते। मतीस् इत्यवस्थायां तत्र नाम स्त्रीलिङ्गे अयं शब्दः भवति इति कृत्वा कथयति व्याख्याता, तस्मात् छसो नः पुंसि इति नत्वस्य पुंस्त्वे विधानादिति भावः। नाम तद् नत्वं पुल्लिङ्गे एव विधीयते। मतिशब्दस्तु पुल्लिङ्गः नास्ति, अयं तु शब्दः स्त्रीलिङ्गः वर्तते। अतः अत्र शशिपरतः पूर्वसवर्णदीर्घानन्तरं यः सकारः लभ्यते तस्य सकारस्य सस्यऋत्वे विसर्गे सति मतीः इति प्रयोगः भवति, न तु मतीन् इति प्रयोगः भवति इति तत्र उक्तम्। समीचीनं। ततः अत्र अग्रे किं कथयति व्याख्याता इति पश्यामः। यतः अग्रिमः क्रमः तृतीयायाः विभक्तेः वर्तते, तद्विषये इदानीमत्र विशेषः अस्ति द्रष्टव्यः। तत्रत्यं यदि स्मरामः वयं क्व हरिशब्दविषये, तर्हि तत्र तु अस्माभिः किं रूपं साधितं? हरये इति रूपं साधितं। क्षन्तव्यः, तृतीयाविभक्तेः एकवचने हरिणा इति रूपं साधितं। सम्यक्। तत्र च आङ्नास्त्रियाम् इत्यनेन सूत्रेण घेः परस्य आङ्ः न स्यात् अस्त्रियाम् इति तत्र उक्तम्। समीचीनं। नाम स्त्रीलिङ्गे तु सा व्यवस्था नास्ति। स्त्रीलिङ्गे तु टा स्थाने न इति आदेशः न भवति, पुल्लिङ्गे भवति। अतः तत्र हरिणा इति रूपम् अस्माभिः साधितं। नपुंसकलिङ्गे अपि अग्रे पठिष्यते, वस्तुना इत्यादिषु। समीचीनं। तर्हि प्रकृते टा नाम स्त्रीलिङ्गं वर्तते इति कृत्वा यः टा वर्तते तस्य टा स्थाने न इति तु न भविष्यति इति तु सत्यं। तर्हि किम् अत्र भविष्यति तदेव कथयति व्याख्याता। कथयन्नस्ति तृतीया एकवचने घित्वां नाभावम् आशङ्क्य आह नात्वन्नेति। नाम घिसंज्ञा तु अस्ति एव अस्य केन यौ स्त्रियाख्यौ नदी इत्यनेन अस्य घिसंज्ञा तु सम्भवत्येव। क्षन्तव्यः, शेषोघ्यसखि यूस्त्र्याख्यो नदी इत्यनेन तु नदीसंज्ञा क्रियते। शेषोघ्यसखि इति किं कथयति? अनदीसंज्ञौ ह्रस्वौ यौ इवर्णो वर्णौ तदन्तं सखिवर्जं घिसंज्ञं स्यात्। तत्र लिङ्गचर्चा न कृता वर्तते। यस्य कस्यापि लिङ्गस्य सखिवर्जं शब्दः यदि कश्चन इकारान्तः ह्रस्व इकारान्तः ह्रस्वोकारान्तः नाम ह्रस्व उकारान्तः यदि अस्ति तर्हि तस्य घिसंज्ञा भवति। तर्हि मतिशब्दस्यापि घिसंज्ञा भवत्येव, वा न वा? अस्यापि घिसंज्ञा भवत्येव। अतः तत्र कथयति व्याख्याता घित्वात् नाभावम् आशङ्क्याः, नाम नात्वम् अत्र स्यात्।
आङ्गो नास्त्रियाम् इत्यनेन इति आशङ्कां पुरस्कृत्य तत्र मूले उक्तवान् नात्वन्नेति। मूले पश्यन्तु, तत्र उक्तं नात्वन्न मत्या, नाम अत्र मति इत्यस्मात् परतः टा इत्यस्य स्थाने न इति न भवति, हरिणा इति वत्। कथयति व्याख्याता, आङ्गो नास्त्रियाम् इति नात्वविधौ अस्त्रियाम् इति पर्युदासात् इति भावः। नाम अस्त्रियाम् इति तत्र पर्युदासः अर्थात् निषेधः कृतः वर्तते इति भावः। समीचीनं। ततः तत्र सामान्येन यण् एव भवति। मति आ इत्यवस्थायाम् इकारस्य स्थाने य इति वर्णः भवति। मत्य आ मेलनेन मत्या इति च रूपं तत्र सिद्धं भवति। समीचीनं। ततः तत्र अग्रे किञ्चित् कथयन्नस्ति, तदेव उक्तं तत्र मूले। नाम स्त्रीत्वात् नत्वाभावः। अस्तु, तत्तु द्विवचने उक्तम्। आमां, तृतीयविभक्तेः एकवचनस्य तु रूपं सिद्धम्। अग्रे किं कथयति तत् पश्यामः। इदन्तत्वात्, नाम ह्रस्व इकारान्तः एषः शब्दः। तृतीयविभक्तेः एकवचने यः विशेषः सः सम्पन्नः। इदानीं चतुर्थी विभक्तिविषये अग्रे अत्र विशेषः वक्ष्यते, परन्तु ततः पूर्वं भवन्तः तृतीयाविभक्तेः द्विवचनस्यापि रूपम् अत्र पश्यन्ति चेत् हरिशब्दवदेव भवति। मतिभ्याम् इति बहुवचने च भिसि सति मतिभिः इति प्रयोगः तत्र भवति। चतुर्थीविभक्तिः आरब्धा वर्तते। चतुर्थीविभक्तिसम्बद्धाः तत्र विचाराः कर्तव्याः वर्तन्ते। तदर्थं व्याख्याता तत्र कथयति, नाम तत्र ईषत् अवतरणिकाम् उक्त्वा तस्यां विभक्तौ प्रवेशं कारयन्नस्ति व्याख्याता। सः कथयति, इदन्तत्वात् यूस्त्र्याख्यौ इति नदीत्वे अप्राप्ते। यूस्त्र्याख्यौ नदी इत्यनेन तु तत्र दीर्घ ईकारान्तस्य दीर्घ ऊकारान्तस्य च नदीसंज्ञा उक्ता इति वयं स्मरामः, एवं खलु? तर्हि प्रकृते तु दीर्घ ईकारान्तः एषः शब्दः नास्ति, एषः तु ह्रस्व इकारान्तः वर्तते, एवं खलु कथयति। इति नदीत्वे अप्राप्ते ङित्सु तद्विकल्पं दर्शयितुमाह। ङित्सु परेषु के ङितः? ङे, ङसि, ङस्, ङि, एते चत्वारः ङितः वर्तन्ते। तर्हि एषु परेषु स्त्रीलिङ्गे विद्यमानाः ये शब्दाः ह्रस्व इकारान्ताः, तेषाम् अपि तत्र ह्रस्व इकारान्तः अपि च ह्रस्व उकारान्ताः वा, तेषां विकल्पेन नदीसंज्ञा भवतु। तदर्थम् अत्र सूत्रम् अस्ति उच्यमानम्। अपि च नदीसंज्ञा विकल्पेन कुतः? यतोहि ङित्सु परेषु स्त्रीलिङ्गे, विशिष्य प्रकृते प्रकरणे इकारान्तस्त्रीलिङ्गे तत्र ङित्सु परेषु नदीसंज्ञाम् आश्रित्य यानि कार्याणि पूर्वम् उक्तानि तानि कार्याणि विकल्पेन भवेयुः। नदीसंज्ञापक्षे नदीसंज्ञाश्रितानि भवेयुः। नदीसंज्ञायाः पक्षे नदीसंज्ञाश्रितानि कार्याणि न भवेयुः। यतोहि चतुर्थी एकवचने अस्माभिः रूपद्वयं साधने, मत्यै मतये इति। एकं रूपं हरये इति वदेव, एकं रूपं किञ्चित् भिन्नं भवति, मत्यै इति। तत्र याडापः इत्यनेन याडागमः करिष्यते, स च आगमः ङितां भवति। तदर्थञ्च तत्र
याडागमः इत्यनेन करिष्यते वा इति द्रष्टव्यं, यतोहि तेन तु आवन्तात् परतः इत्युच्यते। तत्र आडागमः भविष्यति। याडागमः आडागमः केन? आण्नद्याः। याडागमः इत्यस्य कृते तु याडापः इति नियमानुसारम् आवन्तत्वम् अपेक्षितम्। आवन्तत्वप्रसङ्गः नास्ति। आण्नद्याः इत्यनेन आडागमः तत्र करिष्यते। स च तदैव सम्भवति यदा नदीसंज्ञा तत्र भविष्यति। आणनद्याः इत्यनेन तत्र मति आ ए वृद्धिः भविष्यति। आटश्च मति ऐ तदनन्तरं यण् मत्य ऐ मत्यै इति रूपं ततः परं सिद्धं भवति। समीचीनं। ततः तत्र आम् अग्रे कथयति। व्याख्यातारं पश्यन्तु। इदन्तत्वात् नाम एषा पङ्क्तिः पठिता, परन्तु पुनः पठन्नस्मि। इदन्तत्वात् योस्त्र्याख्यौ इति नदीत्वे अप्राप्ते ङित्सु तद्विकल्पं दर्शयितुमाह। आम्, तर्हि ङित्सु परेषु तस्य विकल्पः नाम नदीसंज्ञायाः विकल्पः भवतु। ह्रस्व इकारान्ताः शब्दाः अपि स्त्रीलिङ्गे विद्यमानाः विकल्पेन नदीसंज्ञां प्राप्नुयुः। तदर्थम् अग्रे अत्र अधुना सूत्रम् उच्यमानम् अस्ति। सूत्रं वर्तते ङिति ह्रस्वश्च। प्रथमाध्यायस्य चतुर्थपादस्य षष्ठम् इदं सूत्रम्। अत्र विद्यमानानि कानिचन सूत्राणि अस्माभिः पठितानि, कानिचन च अधुना इदानीं पठिष्यन्ते। तेषु इदम् अधुना पठ्यमानं वर्तते। सूत्रे त्रीणि पदानि वर्तन्ते। ङिति इत्येकं पदं वर्तते, ह्रस्वः इति पदान्तरं वर्तते, च इति च अन्यत् पदं वर्तते। आहत्य त्रीणि पदानि अस्मिन् सूत्रे भवन्ति। न इत्यस्य सः ङित्, तस्मिन् ङिति इत्येवम् अत्र विग्रहः अस्माभिः द्रष्टव्यः, ज्ञातव्यः। समीचीनम्। व्याख्याता कथयति अत्र चकारात् वाक्यद्वयमिदं, नाम चकारग्रहणमत्र कृतं खलु, अतः चकारात् वाक्यद्वयमिदं, नाम अत्र वाक्यद्वयं सम्पद्यते इति भावः। तत् कथं सम्पत्स्यते तत् सूत्रार्थे ज्ञास्यते। नाम वाक्यद्वयेन सूत्रार्थः एषः पूर्तिं गच्छति इति भावः। अग्रे कथयति तथा हि यूस्त्र्याख्यौ नदी इति। तत्रत्य अष्टाध्यायी अस्माकं पुरतः अस्ति। अतः तानि सूत्राणि पश्यन्तः किं किं गतसूत्रेभ्यः अनुवर्तते इति तत्र विवेकः कर्तव्यः। कथयति यूस्त्र्याख्यौ नदी इत्यनुवर्तते। तस्य सूत्रस्य अनुवर्तनम् अत्र भवति। कथयति ईश्च ऊश्च यू। समीचीनम्। तत्र अयं विग्रहः पूर्वमपि दृष्टः। ईश्च ऊश्च यू, नाम ई उ अनयोः पूर्वसवर्णदीर्घे सति नैव ई उ इत्यवस्थायाम् ई इत्यस्य स्थाने इको यणचि इत्यनेन यण् भवति। य उ यू, तदनन्तरं द्विवचने औ प्रत्ययः आगच्छति। यू औ इत्यवस्थायां प्रथमयोः पूर्वसवर्णः इत्यनेन दीर्घः भवति। उ औ अनयोः स्थाने ऊ इत्येव प्रयोगः भवति, अतः यू इति सिद्ध्यति। समीचीनं। ततः तत्र दीर्घाज्जसि च कथयति व्याख्या। दीर्घाज्जसि च इति पूर्वसवर्ण दीर्घनिषेधः भावः छान्दसः। अयं साक्षात् विषयः अस्माभिः यूस्त्र्याख्यौ नदी इति सूत्रपठनवेलायां पठितः वर्तते। पुनः व्याख्याता अत्र स्मारयन् वर्तते तावदेव। समीचीनं। कथयति यतोहि दीर्घात् परतः खलु वर्तते कः जस्
तर्हि तत्र दीर्घाद्यस्य चैत्यनेन पूर्वसवर्णदीर्घस्य निषेधः खलु स्यात्, निषेधे सति तर्हि तत्र यणा खलु भाव्यं। य व अस् इवस् इवः इति वक्तव्यं तर्हि, परन्तु पूर्वसवर्णदीर्घनिषेधस्य अभावः अत्र छान्दसः वर्तते। छन्दोवत् सूत्राणि भवन्ति इति न्यायेन। अस्तु, तत्र स्त्रियाख्यौ इत्युक्तं खलु, तस्य पुनः अत्र विग्रहं स्मारयन्नस्मि, यद्यपि इदमपि पठितं पूर्वं, स्मारयन्नस्ति, यद्यपि इदमपि पठितं पूर्वं। किं कथयति? स्त्रियम् एव आचक्षते, स्त्रियमेव आचक्षाते स्त्रियाख्यौ, यौ शब्दौ स्त्रीलिङ्गमेव कथयतः, अर्थात् स्त्रीलिङ्गे एव भवतः इति भावः। तदेव कथयति नित्यस्त्रीलिङ्गौ इति यावत्, नित्यस्त्रीलिङ्गौ तौ शब्दौ अपेक्षितौ इति। समीचीनं। ततः कथयति नेयं स्थानावस्त्री इति सूत्रं नैवर्ज्यमनुवर्तते। इयं स्थानावस्त्री, इयं स्थानौ अस्त्री इति तत्र न इति निषेधः यः आरम्भे उक्तः सः न भवति, अन्यथा सर्वमपि अनुवर्तते। तत्र कथयति इयङोः स्थानं, तत्र नाम तस्य सूत्रस्य विग्रहम् अत्र कथयन्नस्ति सामान्येन, यद्यपि तत् सूत्रम् अत्र कौमुद्याम् अग्रे पठिष्यते, परन्तु अष्टाध्याय्यां तु पूर्वं वर्तते। समीचीनं। तत्र इयं स्थानौ इत्यस्य विग्रहं प्रदर्शयति, यतः अस्माभिः एतत् सर्वं ज्ञातव्यं भविष्यति, ततः परमेव निधिह्रस्वश्च इत्यस्य सूत्रस्य अर्थः अवगतः भविष्यति। कथयति इयङोः स्थानं, स्थानं नाम स्थितिः, ययोः तौ इति विग्रहः। सम्यक्। कथयति इयं प्राप्तियोग्यौ इत्यर्थः, नाम तादृश इकारान्ताः उकारान्ताः च शब्दाः येषां स्थाने इयङादेशः उमङादेशः च भवितुम् अर्हति। समीचीनम्। अचिष्णुधातुभ्रुवाङ् योर्यङ्, तेन इयङादेशः उमङादेशः च अस्माभिः दृष्टः खलु अजन्तपुल्लिङ्गप्रकरणे। तर्हि ययोः स्थाने सः आदेशः भवति स्म, येषां शब्दानां स्थाने यः आदेशः भवति स्म, तेषां शब्दानां काचित् योग्यता भवति स्म। तत्र तादृशानि अपेक्षितानि निमित्तानि भवन्ति स्म, यत्र येन इयङादेशः उमङादेशः वा तत्र भवितुम् अर्हति स्म। समीचीनम्। अतः अत्रापि तादृश इकारान्ताः उकारान्ताः वा तादृशाः एव अपेक्षिताः, ये इयङादेशम् उमङादेशं च उमङादेशं च प्राप्तुं योग्यौ अथवा योग्याः भवन्ति, तादृशाः अत्र इकारान्ताः उकारान्ताः च द्रष्टव्याः। अग्रे कथयति वामी इत्यतः वा इत्यनुवर्तते, अपि च निश्चयेन अत्र भवन्तः पुरतः अष्टाध्यायीं दृष्ट्वा इति ह्रस्वश्च इत्यस्य सूत्रस्य अर्थाय यत्नं कुर्वन्तु, तदा इतोपि स्पष्टता भविष्यति। कथं तत्र सूत्राणि इमानि सन्ति, कथं कस्मात् किं किम् अस्माभिः अत्र स्वीकृतम् इति। अष्टाध्यायी बुद्धौ वा भवेत्, पुरतः वा भवेत्, नेत्रयोः पुरतः वा भवेत्, तदैव कौमुदी पठनीया इति अस्माभिः पूर्वमपि उक्तम्, अधुनापि उच्यते। यतः अष्टाध्यायी क्रमम् अविज्ञाय कौमुद्याः पठनं दोषाय तु अस्ति एव, किञ्च कष्टकरमपि अस्ति। समीचीनम्। अष्टाध्यायी यदि पुरतः अस्ति अथवा मनसि अस्ति, तस्य क्रमः मनसि अस्ति, कण्ठे वा अस्ति, तर्हि तु तत्र कौमुदी पठनं न दुष्यति, सौकर्याय भवति, वैदुष्यस्य प्रापकञ्च भवति। अस्तु। एवं तर्हि तत्र किं कथयति, वामी इत्यतः वा इत्यनुवर्तनं, वामी इत्यस्मात् सूत्रात् वा इत्यस्य अनुवर्तनं भवति। समीचीनम्। अत्र सन्ति विशेषाः, सूत्रार्थः अग्रे अत्र कर्तव्यः वर्तते, तदर्थम् इतोपि अत्र कालः अपेक्षितः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते। निधिह्रस्वश्च इति सूत्रविषये अग्रे अस्माभिः विस्तरेण पठिष्यते। मतिशब्दस्य रूपाणि सर्वाणि साधयिष्यन्ते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तस्त्रीलिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र एषः अष्टमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।